अमोघ शिवकवच। अस्य श्री शिवकवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुपछन्दः, श्री सदाशिवरुद्रो देवता, ह्रीं शक्तिं, वं कीलकं, श्रीं ह्रीं क्लीं बीजं, सदाशिवप्रीत्यर्थे शिवकवचस्तोत्रजपे विनियोगः। अथ ध्यानम्। वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमप्युग्रं वन्दे शम्भुम् उमापतिम्। वृषभ उवाच। अथापरं सर्वपुराणगुह्यं निःशेषपापौघहरं पवित्रं जयप्रदं सर्वविपद्विमोचनं वक्ष्यामि शैवं कवचं हितायते। नमस्कृत्य महादेवं विश्वव्यापिनीम् ईश्वरं वक्ष्ये शिवमयं वर्म सर्वरक्षाकरं नृणां। शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवम् अव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तं भो अवकाशम् अतीन्द्रियं सूक्ष्मानन्तमाद्यं ध्यायेत् परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धश्चिरं चिदानन्दनिमग्नचेतः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षां। मा पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे तन्नाम दिव्यं वरमन्त्रमूलं धूनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मा रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिर्भति विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मा जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरि लीलः स कालरुद्रोऽवतु मा दवाग्नेर्वात्यादिभीतेरखिलाच्च तापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रम्। कुठारवेदाङ्कुशपाशशूलकपालढक्काक्षगुणानददानः चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायाधघोरो दिशि दक्षिणस्यां। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदा भयाङ्कः त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योधिजातोऽवतु मा प्रतीच्यां। वराक्षमाला भयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायाद्दुदीच्यां दिशि वामदेवः। वेदाभयष्टाङ्कुशपाशटङ्ककपालढक्काक्षकशूलपाणिः सितद्युतिः पञ्चमुखोऽवतान्मां मीशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्यादत भालनेत्रः नेत्रे ममाव्यादभगनेत्रहारी नासां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलं व्यात सततं कपाली वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरिशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मुलं व्यान्मम धर्मबाहुर्वक्षस्थलं दक्षमखान्तकोव्यात्। ममोदरं पातु गिरीन्द्रधन्वां मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात् कटिधूर्जटिरीश्वरो मे। उरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात्। जङ्घायुगं पुङ्गवकेतुर्व्यात् पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनादियां मे मां मध्यां मे वतु वामदेवः। त्र्यम्बकः पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे। पायां निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिःस्थितं माम्। तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मा समन्तात्। तिष्ठन्तं व्याधभुवनैकनाथः पायाद्व्रजन्तं प्रमथादिनाथः। वेदान्तवेद्यो वतु मा निषण्णं मामव्ययः पातु शिवः शयानम्। मार्गेषु मा रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान् मृगव्याध उदारशक्तिः। कल्पान्तकाटोपपटुप्रकोपः स्फुटाट्टहासश्चलिताण्डकोशः। घोरार्यसेनार्णवधूर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यश्वमातङ्गघटावरूथ सहस्रकोटिलक्षायूतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान् मृडो घोरकुठारधारया। निहन्तु दस्युन् प्रलयानलार्चिर्ज्वलतत्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहर्क्षवृकादिहिंस्रान् सन्त्रासयत्विषधनुः पिनाकम्। दुःस्वप्नदुःशकुनदुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुस्सह दुर्यशांसि। उत्पाततापविषभीतिं सद्ग्रहाति व्याधींश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सकलतत्त्वविहाराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवरप्रदाय सकलदुरितार्तिभञ्जनाय सकलजगद्भयङ्कराय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजाभासाय निर्गुणाय निरुपमाय निरूपाय निराभासाय निरामयाय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निस्सङ्गाय निर्मलाय निर्गमाय नित्यरूपविभवाय निरुपमविभवाय निराधाराय नित्यशुद्धबुद्धपरिपूर्णसच्चिदानन्दाद्वयाय परमशान्तप्रकाशतेजोरूपाय जय जय महारुद्र महारौद्र भद्रावतार दुःखदावदारण महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वाङ्गखड्गचर्मपाशाङ्कुशडमरुशूलचापबाणगदाशक्तिभिन्दिपाल तोमरमुसलमुद्गरपट्टिशपरशुपरिघभुषुण्डिशतघ्नि चक्राध्यायूधभीषणकर सहस्रमुख दंष्ट्राकराल विकटाट्टहास विस्फारित ब्रह्माण्डमण्डल नागेन्द्रकुण्डल नागेन्द्रहार नागेन्द्रवलय नागेन्द्रचर्मधर मृत्युञ्जय त्र्यम्बक त्रिपुरान्तक विरूपाक्ष विश्वेश्वर विश्वरूप वृषभवाहन विषभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युभय अपमृत्युभयं नाशय नाशय रोगभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरभयं मारय मारय मम शत्रून् उच्चाटयोच्चाटय शूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कुष्माण्डवेतालमारीगणब्रह्मराक्षसान् सन्त्रासय सन्त्रासय माम भयं कुरु कुरु वित्रस्तं मामाश्वासयाश्वासय नरकभयान् मामुद्धारयोद्धारय सञ्जीवय सञ्जीवय क्षुतृभ्यां मामाप्याययाप्यायय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय त्र्यम्बक सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभ उवाच इत्येतत्कवचं शैवं वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात्। क्षीणायुर्मृत्युमापन्नो महारोगहतोऽपि वा सद्यः सुखं वाप्नोति दीर्घमायुश्च विन्दति। सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते। महापातकसङ्घातैर्मुच्यते चोपपातकैः देहान्ते शिवं वाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यव्याप्स्यसि। इति श्रीस्कन्दमहापुराणे 81सहस्र्यां तृतीये ब्रह्मोत्तरखण्डे अमोघशिवकवचं सम्पूर्णम्।